नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। विष्णोर्नुकम् वीर्याणि प्रवोचं यः पार्थिवानि विममेरजागम् दिजो अर्कभागदुत्तरगम् सधस्थम् विचक्रमाणस्रेधोरुगाजो विष्णोरराटमधि विष्णोः पृष्ठमधि विष्णोश्चप्त्रे स्थो विष्णोऽत्यूरधि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा। तदस्य प्रियमभिपाथो अस्याम् नरो यत्र देवजवो वदन्ति उरुक्रमस्य स हि बन्धुरित्था। विष्णोः पदे परमे मध्व उत्सः प्रतद्विष्णुस्तवते वीर्याय मृगो न भीमः कुचरो गिरिष्ठाः। यस्योरुषु त्रिषु विक्रमणेषु अधिक्षिगन्ति भुवनानि विश्वा। परो मात्रजातनुवा वृधान न ते महित्वमन्वश्नुवन्ति। उभे ते विद्वरजसि पृथिव्या विष्णो देवत्वम् परमस्य वित्से। विचक्रमे पृथिवीमेष एताम् क्षेत्राय विष्णुर्मनुषे दशस्यन्। ध्रुवासो अस्य कीरयो जनासः उरुक्षितिगुम् सुजनिवाचकार। त्रिर्देवः पृथिवीमेष एताम् विचक्रमेष चर्चसम्महित्वा। प्रविष्णुरस्तु तव सस्तवीयान् त्वेषगृह्यस्य स्थविरस्य नाम। अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः। इदम् विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य पागुम् सुरे। त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन्। विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे। इन्द्रस्य युज्यः सखा तद्विष्णोः परमम् पदकम् तदा पश्यन्ति सूरजः। दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवाम् तत्समिन्धते। विष्णोर्यत्परमम् पदम् पर्याप्या अनन्तराजाय सर्वस्तोमोऽतिरात्र उत्तममहर्भवति सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वम् जयति।